प्राणामृतमापु प्राणाने विधास्ताल्मुक्वैधे स्वामीं सर्वजगन्नाथ यावत् पूजाभ्यां तावत् त्वं प्रतिभावेना बिम्बेऽस्मिन् करोति स्थिरो भव वरदो भव सुमुखो भव सुप्रसन्नो भव कंठितो भव प्रसीद करिष्ये कस्य अक्षतं नीलकरुदलेशेन कलशं गन्धवट्पाक्षतैर्भ्यच्चावम् ईशानकलशश्चाग्रे पूर्वे तत्पुरस्सदा अघोरादट्नैव सद्यो जातसपच्चमे उत्तरे वामदेवस्य मध्ये च परमस्वाधो भागे प्राशक्तिष्वोद्भातिकाय शत्रुः भङ्गधाकारं चत्रो भङ्गवाचितः मध्यस्थजलबान्ध्रोवं नाक्षासवात्लगं दत्तरस्थलमुत्कृष्टं दर्वदेर्धात्तमोतमं जिदाहारतं नाक्षास्यवरोमितस्वदवं मा भवाय स्वभूतान्यापप्राणावापशवापूर्णं पयामे यज्ञोपवेदं प्रभुं पवित्रं प्रजाप्रियत् सहजं मृस्तादो आयुष्यमग्रियं मृतमञ्जहत्वं यज्ञोपवेदं बलमस्तेजः यज्ञोपवेदार्धमक्षतां समर्पयामि गन्धद्वारान्दराधर्षां नित्यपुष्टाङ्गरिणे मेश्वरीं सर्वभूतानां तामिहोपक्वे श्रियं त्रिगन्धां धारयामि सुमंगलेरं मधुरमागं समेतवश्यदा शोभाग्यमस्वेदत्वा यथास्तमपरेतना हरिद्रा कुङ्कुमचूर्णां समर्पयामि।